द्वितीयोऽध्यायः। नारद उवाच ज्ञानयज्ञं करिष्यामि शुकशास्त्रगधोज्ज्वलम् भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नदः प्रकारो मया यज्ञः स्तरं दद्वाच्यतामिह महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः दिवसै श्राव्या श्रीमद्भागवती कथा कोऽभिस्तत्र कर्तव्यो ममेदं मृगकामिनः शृणु नारद वक्ष्यामो विनम्राय विवेकिने गङ्गाद्वारसमीपे तडमानन्दनामकम् नानाऋषिगणेदिष्टं देवसिद्धनिषेविदम् नानातरुलताकीर्णं नवकोमलवारुगम् यम्यमेकान्तदेशस्थं हेमपद्मसु सौरभम् यत्समीपस्थजीवानां वैरं चेदसि न स्थितम् ज्ञानयज्ञस्त्वया तत्र कर्तव्यो यः प्रयत्नदः अपूर्वरसरूपा च कथा तत्र भविष्यति पुरस्तं निर्भरं चैव जराजीव कळेवरम् तद्वयं च पुरस्कृत्य भक्तिस्तद्रागमिष्यति यत्र भागवती माता तत्र भक्त्यादिकं व्रजे कथा शब्दं समागम्य तत्रिकं तत्रायते उवाच एवमुक्ता कुमारास्ते नारदेन समं ददग गङ्गाधरं समाजग्मुः कलापानाय सत्वरागास्तडं तेदो धरा कोलाहलोऽप्यभूत् भूलोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवतपीयूषमानाय रसनं बडागा दावन्दाप्याययुः सर्वे प्रथमं ये च वैष्णवाः भृगुर्वसिष्ठश्च गौतमो मेघादिर्देवलदेवराधो रावस्तरागादिसुतश्च शाकलो मृगण्डपुत्राः योगेश्वरौ व्यासपराशरौ च छायाशुभोजाज्वलजग्नुमुख्याः सर्वेऽप्यमी मुनिगणा सखपुत्रशिष्याः स्वस्त्रीभिरायुर्गणलेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रास्तन्त्रासमूर्तयः दश सप्तपुराणानि षट्सहस्राणि तदाययुः गङ्गाद्या सरितस्तत्र पुष्कराणि सरांसि च क्षेत्राणि च दिशः सर्वा गण्डकादिवनानि च नगादयो ययुस्तत्र देवगन्धर्वदानवाः गुरुत्वा तत्र नायाता नृगुः सम्भोग्य चालयते दीक्षिता नारदेनाथ दत्तमासनमुत्तमम् कुमारा वन्दिता सर्वैः निषेदु कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणाः तदन्यत्र दिवौकसः वेदोपनिषदोऽन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः जयशब्दो नमः शब्दः शङ्खशब्दस्तदैव च चूर्णराजा प्रसूनानां निक्षेपः सुमहानभूत् विमानानि समारुह्य कियन्तो देवनायकाः कल्पवृक्षप्रसूनेस्तान् सर्वांस्तत्र समागिरन् सूत उवाच एवं तेषु एकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचिरे स्पष्टं नारदाय महात्मने कुमारावुजुः अधदेवर्णये अस्माभिः महिमा सुखशास्त्रजग यस्य श्रवणमात्रेण मुक्तिः करदले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्या श्रवणमात्रेण हरिश्चित्तं समाश्रयेत् अष्टादशशाकस्रो द्वादशस्कन्धसंविदः परीक्षिच्छुतसंवादः शृणु भागवतं च तावत् संसारचक्रेऽस्मिन् भ्रमते अज्ञानदः पुमान् यावत् कन्नगदा नास्ति सुखशास्त्रकथाक्षणम् किं सुधैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावगैः एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति कथा भागवतस्यापि नित्यं भवति
यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेध सहस्राणि वाजपेयशतानि च सुखशास्त्रकथायाश्च कलाम्नार्कन्ति षोडशी तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गार गया काशी पुष्करं न प्रयागरं सुखशास्त्रकथायाश्च अनेन समधाम्नये श्लोकादं श्लोकपादं वा नित्यं भागवतोद्भवम् पठस्व स्वमुखेनैव यदीच्छसि परां गतिं वेदादिर्वेदमाता च पौरुषं च स्वमेव च त्रयी भागवतं चैव द्वादशाक्षर एव च द्वादशात्मा प्रयागश्च कालः संवत्सरात्मकः ब्राह्मणं च अग्निहोत्रं च सुरवे द्वादशी तथा तुलसी च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैः न पृथग्भावयिष्यते यश्च भागवतं शास्त्रं वाचयेदः ततो निशम् जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्धं श्लोकपादं वा पठेत् भागवतं च यः नित्यं पुण्यमवाप्नोति राजसूयाश्वमेधयोः तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम् अन्धकाले तु येनैव श्रूयते शुकशास्त्रः प्रीत्या तस्यैव वैकुण्ठं गोविन्दो विप्रयच्छति हेमसिंहयुधं चैदत् वैष्णवाय ददाति यः कृष्णेन सह सायुज्यं समुहालभते ध्रुवम् आजन्ममात्रमपि येन षडेन किञ्चित् चित्तं विधाय शुकशास्त्रकथानपीता चाण्डालवच्चकरवद्वदतेन नीदम् विद्या स्वजन्म जननी जनिदुःखभाजा जीवच्छवो निगदितः सदुपापकर्म येन श्रुतं सुखकथा वचनं न किञ्चित् धृतं नरं पशुममं सुविकाररूपम् एवं वदन्ति दिविदेव समाजमुख्याः दुर्लभैव तदा लोके श्रीमद्भागवतोद्भव कोटिजन्मसमुद्धेन पुण्येनैव तु लभ्यते तेन योगनिषेधीमन् श्रोतव्यासा प्रयत्नतः दिनानां नियमो नास्ति सर्वदा श्रवणं मतम् सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मदम् अशक्यत्वाद् खलु भोग्यो विशेषोऽत्र सुधाज्ञया मनोवृत्तिजयश्चैव नियमाचरणं तथा दीक्षां कर्तुमशक्यत्वा सप्ताहश्रवणं मतम् श्रद्धादश्रवणे नित्यं माके तावद्धि यद्फलं तद्फलं सुखदेवेन सप्ताहश्रवणे कृतम् मनसश्चादयाद्रोगात् पुंसान्ते वायुषक्षयात् कले दोषभुगत्वा च सप्ताहश्रवणं मतम् यद्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत् यज्ञा गर्जति सप्ताहः सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोच्चैः तीर्था नित्यं विगर्जति योगात् गर्जति सप्ताहो ध्यानात् ज्ञानाच्च गर्जति किं ब्रूमो गर्जनं तस्य रे रे गर्जति गर्जति शौनक उवाच साश्चर्यमेतत् कथितं कथानकं ज्ञानादिधर्मान् विगणय्य साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकम् उवाच यदा कृष्णो दरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्यापि उद्धवो वाक्यमब्रवीत् उवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह आगतोऽयं कले घोरो भविष्यन्ति पुनः कलागा तत्सङ्गेनैव सन्तोऽपि गमिष्यन्युग्रतां यदा तथा भारवती भूमिः गोरूपेयं कमाश्रये
अन्यो न दृश्यते त्राता त्वत्तत्कमललोचन अलसत्सुदयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः वियोगेन ते भक्ताः कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टम् अध किञ्चित् विचारय इत्युद्धववदः श्रुत्वा प्रभासयाचिन्तयद्धरिः भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद्भवेत् तेजः तच्च भागवते अदधात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतामृतम् तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः सेवनात् श्रवणात् पाठात् दर्शनात् पावनानि सप्ताहश्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि निरस्कृत्य फलौ धर्मो यहीरितः दुःखदारिद्र्य दौर्भाग्य पापप्रक्षालनाय च कामक्रोधजयार्थं हि फलौ धर्मोऽयमीरितः अन्यथा वैष्णवी माया देवैरपि सुदुस्त्यजा कथं त्याज्या भवेत् कुम्भिः सप्ताहोदप्रकीर्तितः सुदुवाच एवं नगाः श्रवणोरुधर्मे प्रकाशमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत्तदानीं तदुच्यते संशृणु शौनकत्वम् भक्तिः सुदौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विलासि श्रीकृष्ण गोविन्द हरे मुरारे नारे नानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशुः सदस्याः कथं प्रविष्टा कथमागतेयं मध्ये मुनीनामिति तर्कयन्तः ऊजुकुमारा वचनं तदानीं कथा तदो निष्पतिताधुनेयम् एवं गिरः सा ससुतानि शम्य सनत्कुमारं निजगादनम्रा तिरुवाच भवद्भिरद्यैव कृतास्मि पुष्टा कलिप्रणष्टा विकदारसेन क्वाहं तु तिष्ठाम्यधुना ब्रुवन्तु ब्राह्मायुधं तां गिरमूचिरे भक्तेषु गोविन्द स्वरूपगत्री प्रेमैकधत्री भवयोगहन्त्री सा त्वं च तिष्ठस्व सुधैर्य संश्रया निरन्तरं वैष्णवमानसानि ततो विदोषा कलिजाय मे त्वां द्रष्टुं न शक्ता प्रभवो विलोके एवं तदाज्ञावसरे विभक्तिः तदा निषण्णा हरिदासु चित्ते सकलभुवन मध्ये निर्धनास्ते विधन्या निवसति हृदि येषां श्रीहरे भक्तिरेव हरिरपि निजलोकं सर्वधातो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनिषदः ब्रूमोद्यते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताविदस्य यत्संशयान् निगदिते लभते सुभक्ता सोदापि कृष्णसमदाम् अलमन्यधर्मैः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिकष्टनिवर्तनं नाम तृतीयोऽध्यायः।